श्रीगणेशाय नमः। कनकधारास्तोत्रम्। अंगं हरेर्पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं त्वमालाम् अंगे कृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वमरेन्द्रपदविभ्रमदान्ददक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमणिमे समनङ्गतन्त्रम् आकेकरे स्थितिकनि निकपाक्षनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाहुवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीवहरणे लमयी विभाते कामप्रदा भगवतो पिकटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तेः भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रमथतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापते तदिहमन्तरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः। दद्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषणे दुष्कर्मगार्ममपनीयचिराय दूरम् नारायण प्रणयनि नयनाम्बुवाः। इष्टाविशिष्टमतयो पिययार्धदृष्ट्या त्रेविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलो दरदीप्तिरिष्टाम् पुष्टिं कृषेष्ट मम पुष्करविष्टरायाः। गिरदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टि स्थिते प्रलयके लिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै राज्ञै नमोऽस्तु रमणीयगुराणवायै
शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनविधिः सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसौ त्वां मुरारी हृदयेश्वरे भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थितिभे कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजुलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषां लोकाधिनाथगृहिणी ममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वां करुणापूरितरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्भूरिवहं त्रयेमये त्रिभुवनमातरं रमाम् गुणाधिकाराः गुरुतर भाग्यभागिनो भवन्ति ते भुवि बुधभावितास्याः नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सर्वाङ्गयुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै देवे प्रसीद जगदेश्वरे लोकमाता कल्याणगात्रि कमले क्षणजीवनाथे दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकय प्रतिदिनं सदयैरपाङ्गै सदरैरपाङ्गै श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं
गामत्स्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहुवये श्रीरमा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहुवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनेमिं शरणं प्रपद्ये अलक्ष्मीर्मैनस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तुं मायान्तराह्याश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां धुराधरसां नित्यपुष्टाङ्करेषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहुवये श्रियं मनसः काममाकुतिं वाचा सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमः श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपाश्रियन्तु स्निग्धानि चिकले तव समय गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्यमयीं लक्ष्मीं जातवेदो आवह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यामिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यं प्रभूतं गावो दास्योऽस्वान् बिन्देयं पुरुषाणां यः शुचिप्रयतो भूत्वा जुह्याद्याज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् फलस्तुतिः पद्मानने पद्म ऊरु पद्माक्षे पद्मसम्भवे तन्मे भजसि पद्माक्षे येन सौख्यं लभाम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे जुषतां देवे सर्वकामाश्च देहि मे पुत्रपौत्रधनं धान्यं हस्तस्वादिगवेरथम् प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबत पुत्रिः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामते भवन्ते कृतपुण्यानां भक्त्या श्रीसूक्त जपेत् सदा वर्षन्तु ते विभावरे दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्य ब्रह्मद्विषोज्जये पद्मप्रिये पद्मिने पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्नधस्ता। श्रीगणेशाय नमः। कनकधारास्तोत्रम् अङ्गं हरेर्पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुल
वैढूर्याभरणं त्वमालाम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वमरेन्द्रपदविभ्रमदान्ददक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमणिमे समनङ्गतन्त्रम् आकेकरे स्थितिकनि निकपाक्षनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाहुवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीवहरणे लमयी विभाते कामप्रदा भगवतो पिकटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडदङ्गनेव मातुः समस्तजगतां महनीयमूर्तेः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रमथतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापते तदिहमन्तरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः दद्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषणे दुष्कर्मगार्ममपनीयचिराय दूरम् नारायण प्रणयनि नयनाम्बुवाः इष्टाविशिष्टमतयो पिययार्धदृष्ट्या त्रेविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलो दरदीप्तिरिष्टाम् पुष्टिं कृशेष्ट मम पुष्करविष्टरायाः गिरदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टि स्थिते प्रलयके लिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै राज्ञै नमोऽस्तु रमणीयगुराणवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु दाले कनिभाननायै
नमोऽस्तु दुग्धोदधि जन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि तद्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनविधिः सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसौ त्वां मुरारी हृदयेश्वरे भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थितिभे कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजुलप्लुताङ्गीम् प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणी ममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वां करुणापूरितरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्भूरिवहं त्रयेमये त्रिभुवनमातरं रमां गुणाधिकाराः गुरुतर भाग्यभागिनो भवन्ति ते भुवि बुधभावितास्याः नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सर्वाङ्गयुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै देवे प्रसीद जगदेश्वरि लोकमातः कल्याणगात्रि कमले क्षणजीवनाथे दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकयत् प्रतिदिनं सदरैरपाङ्गै श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामत्स्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहुवये श्रीरमा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां
मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनेमिं शरणं प्रपद्ये अलक्ष्मीर्मैनस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तुं मायान्तराह्याश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां धुराधरसां नित्यपुष्टाङ्करेषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकुतिं वाचा सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमः श्रियमवासय मे कुले मातरं पद्ममालिनीम् आपाश्रियन्तु स्निग्धानि चिकले तव समय गृहे निच देवीं मातरं श्रियमवासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्यमयीं लक्ष्मीं जातवेदो आवह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यामिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषाणां यः शुचिप्रयतो भूत्वा जुह्याद्याज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् फलस्तुतिः पद्मानने पद्म ऊरु पद्माक्षे पद्मसम्भवे तन्मे भजसि पद्माक्षे येन सौख्यं लभाम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे जुषतां देवे सर्वकामाश्च देहि मे पुत्रपौत्रधनं धान्यं हस्तस्वादिगवेरथम् प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबत पुत्रिः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामते भवन्ते कृतपुण्यानां भक्त्या श्रीसूक्त जपेत् सदा वर्षन्तु ते विभावरे दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्या ब्रह्मद्विषोज्जये पद्मप्रिये पद्मिने पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्नधस्ता। ॐ श्रीगणेशाय नमः। कनकधारास्तोत्रम् अङ्गं हरेर्पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं त्वमालाम् अङ्गे कृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा
मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वमरेन्द्रपदबिभ्रमदान्ददक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमणिमे समनङ्गतन्त्रम् आकेकरे स्थितिकनि निकपाक्षनेत्रम् भूत्यै भवेन्मम भुजङ्गसयाङ्गनाया बाहुवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीवहरणे लमयी विभाति कामप्रदा भगवतो पिकटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तेः भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रमथतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापते तदिहमन्तरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषणे दुष्कर्मगार्ममपनीयचिराय दूरम् नारायण प्रणयनि नयनाम्बुवाः इष्टाविशिष्टमतयो पिययार्धदृष्ट्या त्रेविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलो दरदीप्तिरिष्टाम् पुष्टिं कृशेष्ट मम पुष्करविष्टराया गिरदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टि स्थिति प्रलयके लिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै राज्ञै नमोऽस्तु रमणीयगुराणवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु दाले कनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमा मृतसोदरायै नमोऽस्तु नारायणवल्लभायै
सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि तद्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनिशां कलयन्तु मान्ये यत्कटाक्षसमुपासनविधिः सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसौ त्वां मुरारी हृदयेश्वरे भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थितिभे कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजुलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषां लोकाभिनाथ गृहिणी ममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वां करुणापूरितरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्भूरिवहं त्रयेमये त्रिभुवनमातरं रमां गुणाधिकाराः गुरुतर भाग्यभागिनो भवन्ति ते भुवि बुधभावितास्याः नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सर्वाङ्गयुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै देवे प्रसीद जगदेश्वरे लोकमाता कल्याणगात्रि कमले क्षणजीवनाथे दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकयत् प्रतिदिनं सदरैरपाङ्गै श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामत्स्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहुवये श्रीरमा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहुवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां
तां पद्मनेमिं शरणं प्रपद्ये अलक्ष्मीर्मैनस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तुं मायान्तराह्याश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां धुराधरसां नित्यपुष्टाङ्करेषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे श्रियम् मनसः काममाकुतिं वाचा सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमः श्रियमवासय मे कुले मातरं पद्ममालिनीम् आपाश्रियन्तु स्निग्धानि चिकले तव समय गृहे निच देवीं मातरं श्रियमवासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्यमयीं लक्ष्मीं जातवेदो आवह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यामिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषाणां यः शुचिप्रयतो भूत्वा जुह्याद्याज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् फलस्तुतिः पद्मानने पद्म ऊरु पद्माक्षे पद्मसम्भवे तन्मे भजसि पद्माक्षे येन सौख्यं लभाम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे जुषतां देवे सर्वकामाश्च देहि मे पुत्रपौत्रधनं धान्यं हस्तस्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबत वित्रिः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामते भवन्ते कृतपुण्यानां भक्त्या श्रीसूक्त जपेत् सदा वर्षन्तु ते विभावरे दिवो अभ्रश्च्य विद्युतः रोहन्तु सर्वबीजान्या ब्रह्मद्विषोज्जये पद्मप्रिये पद्मिने पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्नधस्ता। ॐ श्रीगणेशाय नमः। कनकधारास्तोत्रम् अङ्गं हरेर्पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं त्वमालाम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलानि
कमलेया सा मे श्रियं दिशतु सागर संभवाया विश्वमरेन्द्रपद बिभ्रमदान्ददक्ष आनन्द हेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमणिमे समनङ्गतन्त्रम् आकेकरे स्थितिकणि निकपाक्षनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनाया बाहुवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीवहरणे लमयी विभाते कामप्रदा भगवतो पिकटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरतिया तडदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तेः भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रमथतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमातिनि मन्मथेन मय्यापते तदिहमन्तरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकाया दद्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषणे दुष्कर्मगार्ममपनीयचिराय दूरम् नारायण प्रणयनि नयनाम्बुवाः इष्टाविशिष्टमतयो पिययार्धदृष्ट्या त्रेविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलो दरदीप्तिरिष्टाम् पुष्टिं कृशेष्ट मम पुष्करविष्टराया गिरदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टि स्थिति प्रलयके लिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै राज्ञै नमोऽस्तु रमणीयगुराणवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु दाले कनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि तद्वन्दना
नानानि दुरिता हरणोद्यतानि मामेव मातरनिशां कलयन्तु मान्ये यत्कटाक्षसमुपासनविधिः सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसौ त्वां मुरारी हृदयेश्वरे भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थितिभे कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजुलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषां लोकाभिनाथ गृहिणी ममृताब्धिपुत्रीं कमले कमलाक्ष वल्लभे त्वां करुणापूरितरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्भूरिवहं त्रयेमये त्रिभुवनमातरं रमां गुणाधिकाराः गुरुतर भाग्यभागिनो भवन्ति ते भुवि बुधभावितास्याः नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सर्वाङ्गयुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै देवे प्रसीद जगदेश्वरे लोकमाता कल्याणगात्रि कमले क्षणजीवनाथे दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकय प्रतिदिनं सदयैरपाङ्गै सदरैरपाङ्गै।